Bhagavad Gita chapter 2 text 3. क्लैब्यं क्लैब्यं मा मा स्म स्म गमः गमः पार्थ पार्थ। क्लैब्यं मा स्म गमः पार्थ। क्लैब्यं मा स्म गमः पार्थ। क्लैब्यं मा स्म गमः पार्थ। नैतत् नैतत् त्वयि त्वयि उपपद्यते उपपद्यते। नैतत्त्वयि उपपद्यते। नैतत्त्वयि उपपद्यते। नैतत्त्वयि उपपद्यते। क्लैब्यं मा स्म गमः पार्थ। नैतत्त्वयि उपपद्यते। क्लैब्यं मा स्म गमः पार्थ। नैतत्त्वयि उपपद्यते। क्लैब्यं मा स्म गमः पार्थ। नैतत्त्वयि उपपद्यते। शुद्रं शुद्रं हृदय हृदय दौर्बल्यं दौर्बल्यं। शुद्रं हृदय दौर्बल्यं। शुद्रं हृदय दौर्बल्यं। शुद्रं हृदय दौर्बल्यं। त्यक्त्वोत्तिष्ठ त्यक्त्वोत्तिष्ठ परन्तप परन्तप। त्यक्त्वोत्तिष्ठ परन्तप। त्यक्त्वोत्तिष्ठ परन्तप। त्यक्त्वोत्तिष्ठ परन्तप। शुद्रं हृदय दौर्बल्यं त्यक्त्वोत्तिष्ठ परन्तप। शुद्रं हृदय दौर्बल्यं त्यक्त्वोत्तिष्ठ परन्तप। शुद्रं हृदय दौर्बल्यं त्यक्त्वोत्तिष्ठ परन्तप। क्लैब्यं मा स्म गमः पार्थ। नैतत्त्वयि उपपद्यते। शुद्रं हृदय दौर्बल्यं त्यक्त्वोत्तिष्ठ परन्तप। क्लैब्यं मा स्म गमः पार्थ। नैतत्त्वयि उपपद्यते। शुद्रं हृदय दौर्बल्यं त्यक्त्वोत्तिष्ठ परन्तप। क्लैब्यं मा स्म गमः पार्थ। नैतत्त्वयि उपपद्यते। शुद्रं हृदय दौर्बल्यं त्यक्त्वोत्तिष्ठ परन्तप। क्लैब्यं मा स्म गमः पार्थ। नैतत्त्वयि उपपद्यते। शुद्रं हृदय दौर्बल्यं त्यक्त्वोत्तिष्ठ परन्तप। हरे कृष्ण।